ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं एतमजमे सत्यं वच्मि अवावक्तारं अवश्रोतारं अवदातारं अवदातारं अवानूचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् उत्तरातात् अवदक्षिणातात् अवचूर्धातात् अवाधरातात् सर्वतोमां पाहि पाहि त्वमाङ्मयस्त्वञ्चिन्मयः त्वं सच्चिदानन्दाद्वितीयोऽसि प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि प्रत्येति भूमिरापो नलो नीलोऽपः त्वं चत्वारि वाक्पदानि त्वमवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं शक्तित्रयात्मकः त्वं ब्रह्मा त्वं विष्णोस्त्वं रुद्रास्त्वमिन्द्रास्त्वम् अग्नेस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मपूर्ववासुरम् अनुस्वारः परतरः तारेण रुद्धम् ककारः पूर्वरूपम् अनुस्वारश्चान्त्यरूपम् नादः सन्धानम् सयुषा गणेश विद्या नित्रेत् गायत्री छन्दः ॐ गं गणपतये नमः तन्नो दन्ति प्रचोदयात् रदं च वरदं हस्तिर्विभ्राणं मूषकध्वजम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् नमो प्रातपतये नमः प्रमतपतये